केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठस्य शृंगेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्याय पाठः ध्वनिपाठः। या सृष्टिस्रष्टुराद्या वहति विधिहुतं याः वीर्या च होत्री ये द्वे कालं विधत्तः श्रुतिविषयगुणा या स्थिता व्याप्य विश्वं या माहुः सर्वबीजप्रकृतिरिति या प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नस्तनुभिरवतु वस्ताभिरष्टाभिरीशः। तवास्मि गीतरागेण हारिणा प्रसवं मनः एष राजेव दुष्यन्तः सारंगेणातिरम्हसा। सूत्रधारः नाटकस्य कथावस्तुनः अनुगुणं नाटकस्य आरम्भे यत् पात्रं प्रविशति तत् पात्रस्य सूचनां करोति। प्रसंगानुगुणं नट्या गीतं तद्गीतं श्रुत्वा एषः आकृष्टमनः अभूत्। तद्गीतेन आकृष्टमनः अभूत् सूत्रधारः। तत् अहम् आकृष्टोऽस्मि तव गीतरागेण आकृष्टोऽस्मि इति वदन् तद् आकर्षणं कथम् इति उपमानद्वारा निरूपितवान्। किं तत् एष राजेव दुष्यन्तः सारंगेण अतिरम्हसा। अतिरम्हसा अतिवेगयुक्तेन सारंगेण मृगेण राजा दुष्यन्तः इव। राजा दुष्यन्तः यथा आकृष्टः अस्ति तथा अहम् आकृष्टोऽस्मि इति। तर्हि प्रसंगे सः प्रकृतमपि राज्ञः दुष्यन्तस्य प्रवेशमपि सूचितवान्। तर्हि सूचयित्वा नट्या सह निष्क्रान्तो भवति सूत्रधारः इति विचारः गतकक्षायाम् उक्तः। इदानीं ततः प्रविशति मृगानुसारी सचरचापहस्तो राजा रथेन सूतश्च। ततः अनन्तरं मृगानुसारी मृगस्य अनुसरणं शीलं यस्य सः मृगानुसारी। सशरचापहस्तः हस्ते शरचापे गृहीतवान्। कः? राजा दुष्यन्तः। रथेन प्रविशति, रथे उपविष्टः। सूतोऽपि अस्ति। सूतो नाम सारथिः, रथस्य सारथिः। सचरचापहस्तः राजा दशरथः इदानीं प्रविशति। सचरचापहस्तः तत्र समासः कथम्? शरश्च चापञ्च शरचापे। शरचापाभ्यां सहितः सशरचापः। सशरचापः हस्तः यस्य सः। सशरचापः हस्तः यस्य सः सशरचापहस्तः। कः? सशरचापहस्तः राजा दुष्यन्तः। बहुव्रीहिसमासः। आम्। सूतः राजानं मृगञ्च अवलोक्य। राजानं पश्यति, रथे उपविष्टः अस्ति। मृगञ्च अवलोक्य पुरः मृगः धावति। तं मृगं च दृष्ट्वा सूतः वदति आयुष्मन् राजन् कृष्णसारे ददच्चक्षस्त्वयि चाधिज्यकार्मुके मृगानुसारिणं साक्षात् पश्यामीव पिनाकिनम्। कृष्णसारे ददच्चक्षुः त्वयि च अधिज्यकार्मुके मृगानुसारिणं साक्षात् पश्यामि इव पिनाकिनम्। पदच्छेदः एवं पदच्छेदः। कृष्णसारे ददच्चक्षुः त्वयि च अधिज्यकार्मुके मृगानुसारिणं
साक्षात् पश्यामि इव पिनाकिनम्। अन्वयः इदानीं कथमन्वयः? कृष्णसारे अधिज्य कार्मुके त्वयि च ददच्चक्षुः। साक्षात् मृगानुसारिणं साक्षात् पिनाकिनम् इव पश्यामि। पुनः कृष्णसारे अधिज्य कार्मुके त्वयि च ददच्चक्षुः अहं मृगानुसारिणं साक्षात् पिनाकिनम् इव पश्यामि। कृष्णसारे, कृष्णसारः मृगः, हरिणः। कृष्णसारे हरिणे अधिज्य कार्मुके त्वयि च। अधिज्य कार्मुकः राजा, जायुक्त, जा नाम शिञ्जिनी, शिञ्जिनी इत्युक्ते रज्जुः, धनुषः रज्जुः, धनुषः रज्ज्वा बद्धं धनुः अस्ति, अतः अधिज्यं धनुः। तादृश अधिज्य धनुषि अथवा ज्यासहित कार्मुके च ददच्चक्षुः दृष्टिपातं कुर्वन् अहं, सूतः दृष्टिपातं कुर्वन् अहं मृगानुसारिणं, मृगानुसारिणं मृगम् अनुधावन्तं, मृगं वराहरूपं मृगम् अनुधावन्तं साक्षात् पिनाकिनं, साक्षात् पिनाकी शिवः, शिवं शिवमिव पश्यामि, भवन्तं साक्षात् शिवमिव पश्यामि। कः अर्थः? कृष्णसारे कृष्णमृगे, अधिज्य कार्मुके त्वयि च, धनुर्धारिणि त्वयि राजनि दृश्यन्ते च, ददच्चक्षुः दृष्टिपातं कुर्वन् अहं मृगानुसारिणं पिनाकिनं, साक्षात् पिनाकिनं, मृगानुसारिणं मृगं वराहम् अनुधावन्तम्, अनुसारिणम् अथवा मृगस्य वराहस्य अनुसारिणं साक्षात् पिनाकिनं, साक्षात् शिवम् इव पश्यामि इति। कः अभिप्रायः? सूतः मृगं, धावन्तं मृगं पश्यति, पृष्ठे तस्य मृगस्य लक्ष्यं, मृगस्यैव उपरि लक्ष्यं कृत्वा अथवा मृगमेव लक्ष्यं कृत्वा धनुः गृहीत्वा बाणं मृगे लक्ष्यीकृत्य रथे स्थितः अस्ति दुष्यन्तः, तमपि पश्यति। एतदुभयं दृष्ट्वा कथयति, अहं मृगं पश्यन्नस्मि, भवन्तमपि पश्यन्नस्मि, मृगे भवति अपि मम, अहं यदा दृष्टिपातं करोमि, यदा एतद्वयमपि भवन्तं मृगं च यदा पश्यामि, तदा भवान् साक्षात् शिवः इव दृश्यते। कीदृशः शिवः? मृगानुसारी शिवः। कदा? महाभारते एकः प्रसङ्गः आयाति। पाशुपतास्त्रप्राप्तये अर्जुनः इन्द्रकीलपर्वते तपः आचरति वनवासकाले। व्यासस्य महर्षेः वचनम् अनुसृत्य भाविनि काले युद्धं भविष्यति चेत् अस्त्रमपेक्षते इति धिया पाशुपतास्त्रं प्राप्तुं तपः आचरति इन्द्रकीलपर्वते अर्जुनः। शिवः अर्जुनस्य तपसः परीक्षां कर्तुम् आत्मनि नाम शिवे अर्जुनस्य भक्तिः कीदृशी इति ज्ञातुं सः किरातवेषं धरति। वेषं धृत्वा आयाति। पार्वती किं एतत् वराहरूपं धृत्वा धावति, अग्रे धावति। तर्हि पिनाकं धृत्वा, पिनाकं धनुः धृत्वा शिवः
अनुधावति, वराहरूपं मृगम् अनुधावति। सः वराहः समीपमागतः, अर्जुनस्य समीपम् आगतः। अर्जुनः किं करोति? तम् अवरुणति, कं पिनाकिनं शिवम् अवरुणति, शिवस्य अवरोधं करोति, तदुपरि बाणः न प्रयोक्तव्यः इति। तत्र कलहः प्रचलति। ततः परं तयोः युद्धं प्रचलति। शिवः अर्जुनस्य पराक्रमं विज्ञाय पुनः सः शिवे भक्तिमान्, आत्मनि भक्तिमान् अस्ति इत्यपि शिवः अवगच्छति। ततः परं पाशुपतास्त्रप्रदानं भवति, पाशुपतास्त्रं ददाति इति कथा वर्तते महाभारते। किरातार्जुनीयमिति काव्येपि सा कथा निरूपिता अस्ति महाकविना। प्रसङ्गे अत्र सः शिवः अनेन अत्र स्मृतः सूतेन। दुष्यन्तं भवन्तं पश्यामि साक्षात् पिनाकी इव इति अवगतम्। अत्र विशेषाः ज्ञातव्याः। कृष्णसारः मृगविशेषः, सप्तमी विभक्ति एकवचनं। ददच्चक्षुः, चक्षुः ददत्, चक्षुः नाम दृष्टिः, नेत्रमित्यर्थः। प्रकृते दृष्टिः इति, दृष्ट्यर्थेपि चक्षुः अस्ति। चक्षुः ददत् इत्युक्ते दृष्टिं क्षिपन् अहम्, अहमिति अध्यार्तव्यम्। अहं त्वयि युष्मशब्दः, दकारान्तत्रिषुलिङ्गे विश्यमानः युष्मशब्दः त्वं युवां यूयम् इति स्मरन्ति खलु? त्वयि युवयोः युष्मासु इति प्रचलति। सप्तमी एकवचने त्वयि इति। त्वयि अधिज्यकार्मुके त्वयि, अधिज्यकार्मुकः। अधिज्यकार्मुकः, अधिरूढ गुणधनुषि, अधिरूढ ज्या यस्य तत् अधिज्यम्, अधिज्यं कार्मुकम् अधिरूढं ज्या, अधिरूढा ज्या यस्य तत् अधिज्यम्, अधिरूढा ज्या यस्य तत् अधिज्यं कार्मुकम् इत्यर्थः। अधिज्यं कार्मुकं यस्य सः अधिज्य कार्मुकः। कः? दुष्यन्तः। अधिज्य कार्मुकः, अधिज्य कार्मुके त्वयि इति अस्ति। त्वम् अधिज्य कार्मुकः इत्यर्थः। तर्हि अधिज्य कार्मुकः त्वम् इत्युक्ते ज्यासहित धनुर्ग्राही, धनुषः अथवा धनुर्ग्राही इति न, धनुष्पाणिः, ज्यासहित धनुष्पाणिः इत्यभिप्रायः। मृगानुसारिणं, मृगस्य अनुसरणं शीलं यस्य सः मृगानुसारी, मृगानुसारी अनुसारिणौ अनुसारिणः इति अनुसारिन् शब्दः। मृगानुसारिणम् इति द्वितीय एकवचनं। मृगानुसारी कः? पिनाकी। मृगानुसारिणं पिनाकिनं पश्यामि, साक्षात् अव्ययं पश्यामि इव। पिनाकिनं, पिनाकम् अस्य अस्ति इति पिनाकी। पिनाकम् इति धनुषः नाम, शिवस्य धनुषः नाम पिनाकम् इति। पिनाकम् अस्य अस्ति इति पिनाकी शिवः। अत्र उत्प्रेक्षालङ्कारः वर्तते। संभावना स्यात् उत्प्रेक्ष्य। अत्र किम् उत्प्रेक्ष्यते? दुष्यन्तः शिवत्वेन उत्प्रेक्ष्यते। अहं भवन्तम्, अहं दुष्यन्तं साक्षात् शिवमिव पश्यामि। तर्हि दुष्यन्तः शिवत्वेन संभाव्यते, ऊह्यते। संभावना स्यात् उत्प्रेक्षा। एकः पदार्थः पदार्थान्तरत्वेन संभाव्यते चेत् उत्प्रेक्षालङ्कारः। अत्र दुष्यन्तः शिवत्वेन संभाव्यते। अतः किमस्ति?
उत्प्रेक्ष्य अलङ्कारः तत्र सादृश्यम् अपेक्षते सादृश्यं विना संभावना न सम्भवति दुष्यन्तः शिवतुल्यः दृश्यते धनुर्ग्रहणं पुनः मृगे तस्य लक्ष्यं बाणस्य लक्ष्यम् अतः पिनाकस्य सादृश्यमस्ति पिनाकी अपि तादृशः आसीत् तस्मात् सादृश्यबलात् अत्र दुष्यन्तः शिवत्वेन उत्प्रेक्षितः इत्यतः उत्प्रेक्षालङ्कारः सम्भावना स्यात् उत्प्रेक्षा इति लक्षणात् अस्तु अयं श्लोकः अपि परीक्षादृष्ट्या मुख्यः भवति इम्पार्टेण्ट् भवति राजा सूत दूरं ममुना सारङ्गेण वयम् आकृष्टाः अयं पुनः इदानीम् अपि अमुना सारङ्गेण वयं दूरम् आकृष्टाः सूत अनेन सारङ्गेण वयं दूरं बहुदूरम् आकृष्टाः आकृष्य आगताः एनं मृगमेव अनुसरन्तः वयं बहुदूरम् आगताः मृगः तावता तदा एव मृगे लक्ष्यं सन्निविष्टम् अथवा लक्ष्यं सन्निवेशितं किन्तु सः मृगः अस्मान् वञ्चयन् बहुदूरं धावित्वा आगतः अस्ति तेन मृगेण वयं बहुदूरम् आगताः मृगः कथं धावति इति वर्णयति इदानीं मृगस्य धावनं वर्णयति अथवा धावन्तं मृगं वर्णयति पश्य सूत अयं पुनः इदानीमपि ग्रीवाभङ्गाभिरामं मुहुरनुपतति स्यन्दने बद्धदृष्टिः पश्चार्धेन प्रविष्टः शरपतनभयात् भूयसा पूर्वकायं दर्भैरर्धावलीढैः श्रमविवृतमुखभ्रंशिभिः कीर्णवर्त्मा पश्योदग्रप्लुतत्वात् वियति बहुतरं स्तोकमुर्व्यां प्रयाति ग्रीवाभङ्गाभिरामं मुहुः अनुपतति स्यन्दने बद्धदृष्टिः पश्चार्धेन प्रविष्टः शरपतनभयात् भूयसा पूर्वकायं दर्भैः अर्धावलीढैः श्रमविवृतमुखभ्रंशिभिः कीर्णवर्त्मा पश्य उदग्रप्लुतत्वात् वियति बहुतरं स्तोकम् उर्व्यां प्रयाति पुनः कथयामि पदच्छेदं ग्रीवाभङ्गाभिरामं मुहुः अनुपतति स्यन्दने बद्धदृष्टिः पश्चार्धेन प्रविष्टः शरपतनभयात् भूयसा पूर्वकायं दर्भैः अर्धावलीढैः श्रमविवृतमुखभ्रंशिभिः कीर्णवर्त्मा पश्य उदग्रप्लुतत्वात् वियति बहुतरं स्तोकम् उर्व्यां प्रयाति इदानीम् अन्वयं पश्यन्तु पश्य इति पश्य किं पश्य किमस्ति पश्य उदग्रप्लुतत्वात् वियति बहुतरम् उर्व्यां स्तोकं प्रयाति इति अन्तिमचरणे अस्ति पश्य उदग्रप्लुतत्वात् वियति बहुतरम् उर्व्यां स्तोकं प्रयाति कः अयं सारङ्गः अन्वयम् इदानीं पश्यन्तु ग्रीवाभङ्गाभिरामं मुहुः अनुपतति स्यन्दने बद्धदृष्टिः शरपतनभयात् भूयसा पश्चार्धेन पूर्वकायं प्रविष्टः अर्धावलीढैः श्रमविवृतमुखभ्रंशिभिः दर्भैः कीर्णवर्त्मा
उदग्रप्लुतत्वात् बहुतरं वियति उर्व्यां स्तोकं प्रयाति। पुनः कथयामि वा? अस्ति वा तत्र अन्वयः लिखितः अस्ति वा? तर्हि एकवारं कथयामि, पर्याप्तं खलु। अन्वयार्थं पश्यन्तु। ग्रीवाभङ्गाभिरामं, ग्रीवायाः कण्ठस्य भङ्गात्, कण्ठस्य परिवर्तनेन, कण्ठस्य भङ्गः कण्ठस्य परिवर्तनेन अभिरामं मनोज्ञं यथा स्यात् तथा अनुपतति मुहुः अनुपतति स्यन्दने, अनुपतति स्यन्दने नाम पृष्ठभागे विद्यमाने रथे, अनुपतति नाम पृष्ठभागे विद्यमाने अथवा पृष्ठभागे आगच्छति स्यन्दने रथे बद्धदृष्टिः, मुहुः बद्धदृष्टिः, पुनः पुनः स्थापिता दृष्टिः येन सह, बद्धा दृष्टिः येन सह दृष्टिं स्थापितवान्, पुनः पुनः पश्यन्नस्ति, तादृशः मृगः। शरपतनभयात्, बाणस्य पतनभयात्, बाणः इदानीं शरीरे पतति इति भीत्या, तत्र पृष्ठभागे सः धनुः गृहीत्वा अनुधावन्नस्ति रथे स्थित्वा, अतः एषः तं रथं पश्यन् रथे एव दृष्टिं संस्थाप्य अग्रे अग्रे धावति। तस्य मनसि अयं भावः अस्ति, किमिति? शरपतनभयात्, शरः बाणः, बाणस्य पतनभयात्, पतनं भवति इति भीत्या किं करोति? पश्चार्धेन पूर्वकायं प्रविष्टः, पश्चार्धेन शरीरस्य पश्चार्धभागः पूर्वकायं प्रविष्टः, पूर्वभागे प्रविष्टः। शरीरस्य हरिणस्य पश्चार्धभागः इत्युक्ते पृष्ठभागः। शरपतनं कुत्र भवितुमर्हति? पृष्ठे सः शरपतनं करोति चेत्, प्रयोगं करोति चेत् पृष्ठम् एव संलग्नं भवति, अग्रे धावन्नस्ति। अतः पश्चार्धभागः मनसि अस्ति। शरपतनभयात् बाणः पतति चेत् अत्र पतति इति कृत्वा सः भागः सङ्कुचितः अस्ति हरिणस्य पृष्ठभागः। कुत्र? पूर्वकायं प्रविष्टः। एवं सः हरिणः स्वपृष्ठभागं पूर्वभागे एवं प्रवेशयति, भीतिकारणात् शरपतनं स्यात् इति तदुच्यते अत्र। पश्चार्धेन शरपतनभयात्, पश्चार्धेन शरीरस्य पृष्ठभागेन पूर्वकायं प्रविष्टः सः मृगः। पश्चार्धेन पूर्वकायं प्रविष्टः सः मृगः। अर्थावली श्रमविवृतभ्रंशिभिः, धावनेन, अधिकवेगेन धावनेन आयासः जातः, श्रमः आयासः जातः। श्रमवशात् विवृतभ्रंशिभिः, मुखम् उद्घाटितमस्ति, तत्कारणात् मुखात् पतन्तः सन्ति दर्भाः, आहारार्थं भोक्तुं मुखे स्थापिताः दर्भाः इदानीं धावनसमये श्रमकारणेन मुखम् उद्घाटितम्। अतः अर्धावलीढैः, अर्धम् अवलीढैः, दर्भाः पूर्णतया बहिः न पतन्ति, अर्धं जग्ध्वा, अवशिष्टम् अर्धं दर्भस्य अर्धभागः यः अस्ति सः। अतः अर्धावलीढैः, अर्धभागः अवलीढः, अर्धावलीढैः। श्रमविवृतभ्रंशिभिः, अत्यन्तश्रमवशात् किम् उद्घाटित मुखात् भ्रंशिभिः, पतद्भिः, दर्भैः, दर्भैः तृणविशेषैः, कीर्णवर्त्मा, कीर्णवर्त्मा नाम कीर्णं वर्त्म येन सह,
कीर्णवर्त्मा मार्गः येन हरिणेन मार्गः विकीर्णः अस्ति दर्भैः विकीर्णः अस्ति केन हरिणेन अतः कीर्णवर्त्मा हरिणः अयं हरिणः मृगः स्वमुखे स्थापित दर्भं श्रमवशात् पातयन् अस्ति किमर्थं मुखे स्थापयितुं न शक्नोति अधिकवेगेन धावनसमये मुखं स्वयम् उद्घाटितं भवति श्वासोच्छ्वासक्रिया अपि मुखेन कर्तव्या भवति अधिकश्रमकारणेन किञ्चिदिव भुक्तमासीत् तृणम् इदानीं धावनकारणेन पूर्णतया भोक्तुं न शक्तं मुखम् उद्घाटितं ततः ते पतन्तः सन्ति मार्गे तादृशमार्गः तथा कृतः मार्गः तृणैः विकीर्णः कृतः अनेन तादृशः अयं हरिणः इतोपि स्वारस्यं किमस्ति पश्य उदग्रप्लुतत्वात् वेगेन डयते वेगेन धावति हरिणः धावति इत्युक्ते डयते खलु अतः उदग्रप्लुतत्वात् अत्यन्तम् उदग्र अत्यन्तम् उन्नतभागं प्लवते इत्युक्ते कूर्दति उन्नतं कूर्दति उदग्रप्लुतत्वात् अधिककालं वियति आकाशे उदग्रप्लुतत्वात् बहुतरम् अधिककालं वियति आकाशे उर्व्यां स्तोकं प्रयाति उर्व्यां भूम्यां स्तोकं प्रयाति अल्पं प्रयाति अन्तिमचरणे वर्ण्यते अयं हरिणस्य धावनं वर्ण्यते वेगेन धावन् अस्ति वेगेन धावनकाले कथं दृश्यते आकाशे एव अधिककालं तिष्ठति हरिणः इति भाति भूम्यां तु अल्पकालमेव तिष्ठति इति भाति केवलं पादस्पर्शः पुनः कूर्दनं पादस्पर्शः पुनः कूर्दनं स्पर्शः कूर्दनं तर्हि पश्यामः आकाशे एव अधिककालं तिष्ठति भूमौ अल्पकालमेव तिष्ठति इति वेगातिशयः अनेन सूचितः भवति पश्य उदग्रप्लुतत्वात् लघु कूर्दनं करोति चेत् पुनः पुनः भूमौ पादक्षेपः भवति किन्तु एवं उदग्रप्लुतत्वात् उन्नतदेशं प्लवते इति कृत्वा वियति आकाशे बहुतरम् अधिककालम् उर्व्यां भूम्यां किमस्ति स्तोकम् अल्पं प्रयाति गच्छति इति अन्वयार्थोऽपि ज्ञातः खलु अत्र तर्हि भीत्या धावतः हरिणस्य वर्णनं शरपतनभीत्या दुष्यन्तशरपतनभीत्या धावतः हरिणस्य वर्णनम् अस्मिन् श्लोके कृतमस्ति तस्य धावनं वर्णयति दुष्यन्तः पश्य भोः एवं हे सूत एवं धावति हरिणः इति तस्य हरिणः स्वभावतः एव सुन्दरः भवति दर्शनीयः भवति इदानीं सः धावन् अस्ति अस्तु नाम तस्य भीतिः किन्तु धावनवेलायां तस्य सौन्दर्यं कथम् अत्र प्रतिपादितम् इति चेत् ग्रीवाभङ्गाभिरामं सः अग्रे धावन् अस्ति किन्तु पुनः पुनः एवं पृष्ठे स्यन्दनं पश्यन् अस्ति अतः ग्रीवाभङ्गाभिरामं तस्य एवं ग्रीवाभङ्गः अभिरामः अस्ति अभिरामो नाम मनोज्ञः इत्यर्थः ग्रीवाभङ्गः कण्ठदेशस्य भङ्गः नाम परिवर्तनं तिर्यग्दर्शनं मनोज्ञमस्ति तथा सः किमस्ति मुहुः पुनः पुनः स्यन्दने बद्धदृष्टिः स्यन्दनं नाम रथः इत्यर्थः स्यन्दने रथे बद्धदृष्टिः बद्धा दृष्टिः येन सः दृष्टिं स्थापितवान् हरिणः एवमेव पश्चार्धेन प्रविष्टः शरपतनभयात् भूयसा पूर्वकायं सः शरः पतति चेत् पृष्ठभागे एव पतति तस्य लक्ष्यं हरिणस्य किन्तु हरिणः पुरतः धावन् अस्ति स्यन्दनं रथः पृष्ठे आयाति विद्यमानः दुष्यन्तः बाणप्रयोगं करोति चेत् पृष्ठे एव संलग्नं भवति हरिणस्य इति कृत्वा हरिणस्य पृष्ठभागः एवं पूर्वभागं प्रविष्टः
अस्माकमपि तथैव खलु कुत्रापि गमनसमये मार्गस्य पार्श्वे कण्टकाः सन्ति चेत् कण्टकः यं देशं स्पृशति इति अस्माकं मनसि चिन्ता भवति, सः देशः शरीरस्य सः अवयवः सङ्कुचितः भवति। एवं खलु, सः एव अवयवः सङ्कुचितः भवति। अत्र अस्मिन् पार्श्वे कण्टकं संलग्नं भवति इति अस्ति चेत् एवं सङ्कोचः भवति शरीरस्य वामहस्तभागः। एवमेव अत्रापि अस्य हरिणस्य पश्चार्धभागः पूर्वार्धं प्रविशति। पश्चार्धेन प्रविष्टः, पूर्वकायं प्रविष्टः, पूर्वशरीरं प्रविष्टः इति सम्यक् सर्वम् आकलयन्तु। वेगेन धावन्नस्ति, स्यन्दनमपि पश्यन्नस्ति, पुनः पृष्ठभागः अपि पूर्वभागे अन्तर्हितः अस्ति। मुखे विद्यमानः दर्भः अपि, दर्भः नाम किं भोजनकालः, तृणानि अत्ति, तस्मिन् समये एव दुष्यन्तः खलु आगतः, तदा एव दुष्यन्तः आगतः। अतः दुष्यन्तदर्शनेन झटिति ततः धावितुम् आरब्धः अस्ति। तर्हि गृहीतं तृणं मुखे अस्ति, किञ्चिदिव अवलीढमपि अवशिष्टं भोक्तुं न शक्तम्। इदानीं धावनवेलायां मुखभ्रंशिभिः मुखम् उद्घाटितमिति कृत्वा ततः तानि तृणानि मार्गे पतन्ति सन्ति। एतादृश रीत्या हरिणः आकाशे अधिककालं गच्छति, भूमौ अल्पकालमेव तिष्ठति, वेगातिशयः अस्ति इति कृत्वा इति श्लोकस्य अस्य अर्थः। ग्रीवाभङ्गाभिरामं, ग्रीवायाः भङ्गः ग्रीवाभङ्गः, ग्रीवाभङ्गेन अभिरामः यथा स्यात् तथा ग्रीवाभङ्गाभिरामं बद्धदृष्टिः इत्यत्र विशेषणं। ग्रीवाभङ्गाभिरामं यथा स्यात् तथा बद्धदृष्टिः। मुहुः इत्युक्ते अव्ययं, मुहुः पुनः पुनः इत्यर्थः, पुनः इत्यर्थः। अनुपतति स्यन्दने, सति सप्तमी, सति सप्तमी नास्ति सप्तमी, अनुपतति स्यन्दने। शत्रन्तरूपम् अनुपतति इत्यत्र अनुपतन् अनुपतन्तौ अनुपतन्तः, अनुपतति स्यन्दने। अनुपतति नाम पृष्ठभागे आगच्छति स्यन्दने इत्यर्थः। आगच्छति इति क्रियापदं न, आगच्छन् शत्रन्त सप्तमेकवचनम्। अनुपतन् अनुपतन्तौ अनुपतन्तः, अनुपतति अनुपतत्योः अनुपततोः अनुपतत्सु, अनुपतति सप्तमेकवचनम्, अनुपतति स्यन्दने। बद्धदृष्टिः, बद्धा दृष्टिः येन सह बद्धदृष्टिः। कः बद्धदृष्टिः? अनुपतति स्यन्दने बद्धदृष्टिः कः? मृगः। बद्धा दृष्टिः येन सह। पश्चार्धेन, पश्चार्धं नाम पृष्ठभागः, पश्चार्धेन प्रविष्टः। पश्चार्धं, पश्चार्धे, पश्चार्धानि, पश्चार्धेन तृतीयैकवचनं। शरपतनभयात्, शरस्य पतनं शरपतनं, शरपतनात् भयं शरपतनभयं, तस्मात् शरपतनभयात्। शरस्य पतनं शरपतनं, शरपतनात् भयं शरपतनभयं, तस्मात् शरपतनभयात्। भूयसा अव्ययं। पूर्वकायं, पूर्वकायं कायस्य पूर्वं पूर्वकायम् इति पूर्वनिपातः भवति। कायस्य पूर्वं पूर्वकायं, निपातः, पूर्वपदस्य पूर्वनिपातः, कायस्य पूर्वं पूर्वकायम्। दर्भैः, दर्भः नाम तृणविशेषः। दर्भः, दर्भो, दर्भाः।
अर्धावलीढैः अर्धम् अवलीढं यस्य येषां ते अर्धावलीढाः अर्धम् अवलीढं येषां ते अर्धावलीढाः दर्भाः अर्धम् अवलीढाः श्रमविवृत मुखभ्रंशिभिः श्रमविवृत श्रमेण विवृतं विवृतम् इत्युक्ते उद्घाटितम् इत्यर्थः श्रमेण विवृतं श्रमविवृतं श्रमविवृतञ्च तत् मुखञ्च श्रमविवृतमुखं श्रमविवृत मुखेन भ्रंशिनः मुखात् श्रमविवृतमुखात् भ्रंशिनः श्रमविवृतमुखभ्रंशिनः तैः श्रमविवृतमुखभ्रंशिभिः श्रमेण विवृतं श्रमेण विवृतं श्रमविवृतं श्रमविवृतं च तत् मुखञ्च श्रमविवृतमुखं श्रमविवृतमुखात् भ्रंशिभिः श्रमविवृतमुखभ्रंशिभिः भ्रंशिनः इति करणीयं प्रथमम् अनन्तरं तैः भ्रंशिभिः इति वक्तव्यम् कीर्णवर्त्मा कीर्णः नाम विकीर्णः इत्यर्थः कीर्णं वर्त्म येन सह कीर्णवर्त्मा मृगः बहुव्रीहिसमासः कीर्णं नाम विकीर्णं वर्त्मा इत्युक्ते मार्गः अयनं वर्त्म मार्गाद्वपन्थान पदवी श्रुतिः इति कोशः वर्त्म वर्त्मवर्त्मनि वर्त्मानि वर्त्मशब्दः नकारान्त नपुंसकलिङ्गशब्दः अत्र बहुव्रीहिसमासे तावत् पुंसि अस्ति वर्त्मवर्त्मनि वर्त्मानि अत्र तु कीर्णवर्त्मा मृगः कीर्णं वर्त्म येन सह दर्भैः मार्गः विकीर्णः येन मृगेण सह भवति कीर्णवर्त्मा मृगः अतः कीर्णवर्त्मा अत्र तु कीर्णवर्त्मा कीर्णवर्त्मानौ कीर्णवर्त्मानः इति पुंसि नकारान्त पुल्लिङ्गशब्दः कीर्णवर्त्मन् शब्दः वर्त्मशब्दस्तु नकारान्त नपुंसकलिङ्गः वर्त्मवर्त्मनि वर्त्मानि इति चलति ज्ञातं वा वर्त्मशब्दः कस्मिन् लिङ्गे अस्ति वर्त्मशब्दः पुल्लिङ्गे वा नपुंसकलिङ्गे अस्ति वर्त्मवर्त्मनि वर्त्मानि समासात् अत्र पुल्लिङ्गे कीर्णवर्त्मशब्दः पुल्लिङ्गे कीर्णवर्त्मा अत्र हरिणः पश्य दृशिर्प्रेक्षणे धातुः लोट् लकारे मध्यमपुरुषे एकवचनं पश्यतु पश्यतात् पश्यतां पश्यन्तु पश्य पश्यतं पश्यत पश्यानि पश्याव पश्यामः पश्य लोटि दृशिर्प्रेक्षणे धातुः लोट् लकारे मध्यमपुरुषे एकवचनम् उदग्रप्लुतत्वात् उदग्रे प्लुतः उदग्रप्लुतः उदग्रप्लुतस्य भावः उदग्रप्लुतत्वं तस्मात् उदग्रप्लुतत्वात् वियति आकाशे दीर्घकालमस्ति इत्यस्य हेतुः उदग्रप्लुतत्वं बहुकालं बहु उन्नतं कूर्दति प्लवते इति कारणात् बहुतरं वियति नाम आकाशे इत्यर्थः वियद्विष्णुपदं वातु इति कोशः अन्तरिक्षम् इत्यर्थः वियत् इति वियति सप्तम् एकवचनम् आकाशे इत्यर्थः बहुतरं स्तोकम् अल्पम् उर्व्यां प्रयाति उर्व्यां नाम उर्वी भूमि भूम्यां प्रयाति प्रउपसर्गपूर्वक या प्रापणे धातुः लट् लकारे प्रथमपुरुषे एकवचनं प्रयाति प्रयातः प्रयान्ति तदेश कथम् अनुपतत एव मे प्रयत्नप्रेक्षणीयः संवृत्तः तद् तस्मात् एषः कथम् अनुपततः एव मे अनुपततः नाम अनुधावतः
तस्य पृष्ठतः अनुधावतः एव मम प्रयत्नप्रेक्षणीयः संवृत्तः, प्रयत्नपूर्वकम् अवलोकनीयः जातः इत्युक्ते बहु दूरं गतः इत्यर्थः। किञ्चित् मध्ये मध्ये समीपम् आयाति। तस्य हरिणस्य धावनवेगस्य ह्रासकारणाद्वा अथवा रथस्य वेगाधिक्यकारणाद्वा मध्ये मध्ये एव द्वयोः सामीप्यं, रथस्य हरिणस्य च सामीप्यं मध्ये क्वचित् जायते, क्वचित् विप्रकर्षः दूरं जायते। प्रकृते सः हरिणं पश्यन् वर्णितवान्, क्षणाभ्यन्तरे एव हरिणः प्रयत्नप्रेक्षणीयः संवृत्तः, प्रयत्नपूर्वकं हरिणः अवलोकनीयः। अरे कुत्र अस्ति भो हरिणः इति बहु दूरे गतः इत्यर्थः। प्रयत्नपूर्वकं प्रेक्षणीयतां गतः हरिणः। अतः प्रयत्नेन प्रेक्षणीयः, प्रयत्नप्रेक्षणीयः संवृत्तः कः? हरिणः, क्षणाभ्यन्तरे एव इति सूतं प्रति कथयति सूतः आयुष्मन्। ग्रीवाभङ्गाभिरामम् इति श्लोके स्वभावोक्त्यलङ्कारः अस्ति। स्वभावोक्तिः स्वभावस्य जात्यादिस्थस्य वर्णनम् इति। पदार्थस्य जात्यादिगतस्वभावः यः अस्ति तस्य वर्णनमेव स्वभावोक्तिः इति। स्वभाववर्णनं, यथावद्वर्णनं। प्रकृते हरिणः भीतः धावन् हरिणः वर्णितः। भीतस्य धावतः हरिणस्य स्वभावः यथावद्वर्णितः। अत्र न उत्प्रेक्ष्य न वा उपमा अथवा न वा अतिशयिततया वर्णनं। धावन् हरिणः कथं भवति? एवमेव भवति। तर्हि धावतः हरिणस्य स्वभावस्य वर्णनात् स्वभावोक्त्यलङ्कारः अस्ति। भयानकरसः कस्य? हरिणमूलकतया, मृगमूलकतया। भवान् मृगमूलं कृत्वा यदि चिन्तयति अत्र भयानकरसः, भीतः अस्ति हरिणः। हरिणस्य भीतिः ज्ञायते खलु, एषः मामिदानीं मारयति इति। अतः हरिणपृष्ठे विद्यमानरथस्थस्य दुष्यन्तस्य बाणदर्शनेन दुष्यन्तः अत्र किं भवति? भयानकरसम् उद्भावयति, भीतिम् उद्भावयति हरिणे। तद्वारा भयानकरसः अस्ति इत्यपि अवगन्तव्यम्। आयुष्मन् उद्घातिनी भूमिरिति मया रश्मिसंयमनात् रथस्य मन्दीकृतो वेगः। अरे कथं क्षणाभ्यन्तरे एव प्रयत्नप्रेक्षणीयः संवृत्तः इति दुष्यन्तः अवदत्। तस्य कारणम् अवदत्। अरे अत्र भूमिः उद्घातिनी भूमिः अस्ति। उद्घातिनी भूमिः इत्युक्ते निम्ना भूमिः। भूमिः समतला भवति चेत् वेगः समानः भवति। अत्र निम्ना अस्ति भूमिः। समतला आसीत्, वेगेन आगताः, मध्ये गर्तः आगतः। तर्हि भूमेः उच्चावचता अस्ति। उच्चावचता कारणात् मया रथस्य वेगः मन्दीकृतः, मन्दं यथा स्यात् तथा कृतः। इत्युक्ते वेगं सः ब्रेक् स्थापितवान्। कः? सूतः। अतः मया रथस्य वेगः मन्दीकृतः इति कारणात् हरिणः प्रयत्नप्रेक्षणीयः संवृत्तः इति तस्य कारणम् उक्तवान्। तेन मृगः एषः विप्रकृष्टान्तरः सम्प्रति समदेशवर्तिनस्ते न दुरासदो भविष्यति। तेन कारणेन एषः मृगः विप्रकृष्टान्तरः। विप्रकृष्टान्तरः नाम दूरं गतः। विप्रकर्षः इत्युक्ते दूरं, विप्रकृष्टान्तरः इत्युक्ते दूरवर्ती संवृत्तः। सम्प्रति समदेशवर्तिनः ते न दुरासदो भविष्यति।
सम्प्रति तु गर्तः नास्ति, समप्रदेशः अस्ति, अतः झटिति अहं वेगं वर्धयामि, ते दुरासदो न भविष्यति, नाम झटिति सुखेन तं हरिणं द्रष्टुं भवान् शक्नोति इत्यर्थः। तर्हि तेन हि मुच्यन्ताम् अमीशवः। तर्हि अहं समीपम् आगच्छति तदा तर्हि मुच्यन्ताम् अमी ईशवः ईशवः मुच्यन्ताम् अमी ईशवः। तर्हि अहं बाणान् प्रयुञ्जे, बाणप्रयोगं करोमि हरिणस्य उपरि इति। यदा ज्ञापयति आयुष्मान् रथवेगं निरूप्य आयुष्मन् पश्य पश्य। तर्हि पुनः रथवेगं वर्धयति। अहम् इदानीं रथं वेगं वर्धयामि इति उक्तवान् सूतः। राजा वदति, हा भवान् रथवेगं वर्धयति चेत् हरिणः दृष्टिपथमायाति, अहं बाणप्रयोगं कर्तुं शक्नोमि इति उक्तवान्। तदा भवदुक्तरीत्या तर्हि अहं रथवेगं वर्धयामि इति सूतः रथवेगं वर्धयति। मुक्तेषु रश्मिषु अग्रे रथवेगे वृद्धे किं भवति इति वयम् अग्रिमकक्षायां पश्यामः। सुकृति जनहृदि परिलसित शुभवरद भाषा संस्कृतम् भुवन भाषा संस्कृतम् भवन भाषा संस्कृतम् भरत भुवि परिलसित काव्यमन